ريموت كنترول ده 35 किम् एतत् दर्शयति रक्तवर्णेन भवती एतत् प्लस् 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 इत्यादिकं निष्कासितवती वा आमाम् तद् न निष्कासनीयम् आदिमपङ्क्तिचतुष्टयं न स्प्रष्टव्यं पश्यामि किं कर्तुं शक्यते इति प्रत्यानेतुम् अत्र एतत् ओहो एतत् परिवर्तितम् इति दर्शयति तदनन्तरम् अन्यत् किं परिवर्तितम् एतानि निष्कासितानि तदनन्तरं रुद्रधर्मतत्त्वम् अस्तु अत्र एतद् एषः विभागं न दर्शयति अतः अत्र एतद् मास्तु यतोहि न विभागसूचकः खलु केवलं हेडिङ्ग् अस्ति तावदेव श्रूयते वा आमां हा अतः तद् मास्तु तत्र मूलं टीका समीचीनम् एवं कुर्वन्ति अस्ति तदनन्तरं तत्र किं कृतम् नूतनपङ्क्तिः स्थापिता तदनन्तरम् अत्र एका बिन्दु निवारिता अस्तु तर्हि अस्यां सञ्चिकायां दृश्यमानायां सर्वाणि अपि परिवर्तनानि सन्ति इति सत्यं वा न किमपि अस्य रक्षणेन किमपि न नश्यति इति भवती चिन्तयति प्रश्नो नावगतो वा पुनः एकवारं वदति वा हा इदानीं यद्दृश्यते यत्किञ्चित् अस्यां सञ्चिकायां सद्यः दृश्यते तदेव रक्षामश्चेत् न काचित् हानिः खलु न अस्तु तर्हि तदेव कुर्याम कथमिति पश्यामि केवलं यत्र कुत्रापि बहु दीर्घं स्पेस् आसीत् तत् निष्कासितवती परन्तु तथापि एतत् 297 changes 297 changes तावत् कथम् पङ्क्तयः बहवः पङ्क्तयः आसन् खलु तानपि निष्कासितवती ओहोहो तत् बह्व्यः पङ्क्त्यः निष्कासिताः वा अस्तु अस्ति सद्यः किं कुर्मः एतद् कापि करोमि तदनन्तरं नोट् प्याड् इति नोट् प्याड् उद्घाटयितुं नोट् प्याड् इति उद्घाटयतु एतानि तु पूर्वं तानि एव तादृशमेव नोट् प्याड् उद्घाटयतु किम् अभवत् इदानीं न नूतनम् दृश्यते आवश्यकं वा एतत् इदानीं किमपि न दृश्यते नोट् प्याड् ओ उद्घाटितमस्ति उद्घाटयति न मह्यं दृश्यते यतोहि भवती स्क्रीन् शेर् सम्यक् न कृतवती वा केवलम् एतद् फैर्फाक्स् दर्शय इति अनुमतिं दत्तवती वा ओ एवं तथा दृश्यते अहम् एक्सिट् न भवती पुनः शेर् करोतु पश्यतु इदानीम् एतत् पुनः दृश्यते परन्तु अन्यत् किमपि न द्रष्टुं शक्नोमि यतोहि भवती शेर् स्क्रीन् इति न कृतवती केवलं विण्डो इति किमपि कृतवती हा विण्डो इति ते पृष्टवन्तः अतः तस्मिन् नैव समये पुनः करणीयं इदानीं स्टाप् पार्टिसिपेण्ट् शेरिङ्ग् इति करोमि तदनन्तरं पुनः शेर् करोतु स्क्रीन् शेर् करोतु
इदानीं दृश्यते वा? हा इदानीं दृश्यते अस्तु एतद् पुरातनपाठः खलु एतत् कुत्रचित् रक्षामः ओ तर्हि आदौ रिक्वेस्ट् रिमोट् कण्ट्रोल् अस्तु पुनः रिक्वेस्ट् कृतवान् ददातु अस्तु एतद् रक्षितम् यागतं वा इति न स्पष्टम् इयमेव अन्तिमपङ्क्तिः वा इति ओके एतदेव अन्तिमपङ्क्तिः इति दृश्यते करेक्षन्स् इति कृतम् ओके एतावत् विलम्बो भवति वा एतावान् विलम्बः सञ्चिकारक्षणार्थम् आं वा ओहो तावान् विलम्बः अन्तर्जालसेवायाः गतिः मन्दा वा तथापि किमर्थमेवम् परिवर्तनं तु सम्यक् कर्तुं शक्नोमि, किन्तु यदा अहं सेव् इति करोमि तत्र एतावान् विलम्बो भवति एतद् विचित्रं आम् सर्वदा वा कदाचिदेव वा एतत् समये वा तथा च गतसमये एव अभवत्। पूर्वं प्रथमवारं यदा अहं कृतवती तत्तु सरलम् एव आसीत्। एवं वा अस्तु मध्ये अपि कुत्रचित् प्लस् टैम् इति आसन्, तानपि निष्कासितवती इति मन्ये, तस्मात् कारणात् भवति वा? पुनर्वदतु मध्ये किमपि किम् मध्ये अपि यदा अहं
बहुवः पङ्क्तयः आसन् तान् अहं निष्कासितवती तत्रापि प्लस् सैन् इति आसीत् तस्मात् कारणात् किमपि प्लस् सैन् इति आसीत् वा? किं मध्ये दर्शयितुम्? इदानीं भवान् योजितवान् खलु अत्र आमामां वदतु. उपरि एव तथैव मध्ये अपि आसन् अहं मध्ये कुत्रचित् तान् अपि निष्कासितवती इति अहं चिन्तयामि. ओ प्लस् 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 इति वा? आमाम् तद्विषये अहं व्यस्मरमेव, पश्यामि तद् प्रत्यानेतव्यं. तस्य सम्बन्धो नास्ति वस्तुतः. ओ अत्र स्थापितवान्, तस्य सम्बन्धो नास्ति, अनेन कारणेन विलम्बो भवति इति नास्ति, अन्यत् किमपि कारणं स्यात्, पश्यामि. एतावन् विलम्बः न स्वाभाविकः. इतः एव पुल् रिक्वेस्ट् प्रेषयितुं शक्यते इति दृश्यते. विश्वास मीरा कनी एन्मा कन्नड ले हेला टाइप पढ़त के एन्मा चल कुर्ती नहीं होगे अपनी पढ़ के लिखा रहूँगा आना था नोट्स पढ़ चें मेल पिंगे मेले डाक्टर कीले डाक्टर पढ़ मरते इपो कॉल लिख रहे प्रूफ रखें. अब पोस्ट को दी मुझे भी पढ़ दे की था रिफ्रेश कृत्वा पश्यामि. रिफ्रेश किमपि दृश्यते वा यथा कार्यं करोति इति? किमपि दर्शयति अधः? अहं न द्रष्टुं शक्नोमि अधो भागं, न किमपि तथा दर्शयति खलु? ओ न, अत्र कार्यं करोमि इति दर्शयति. तद् विचित्रम् अस्तु. भवती किं करोतु, एवमेव अत्रैव कार्यम् अनुवर्ततां, किन्तु नोट् पेड् उद्घाटितमस्ति खलु,
तत्र अपि रक्षतु सद्यः, यावत् एतद् न पूर्णं भवति, पश्यतु अत्र चलति खलु, दृश्यते खलु, तद् यावत् यदि दशनिमेषेषु न पूर्णं भवति, न स्थिरं भवति, तर्हि मह्यं सूचयतु अन्यम् उपायं कमपि चिन्तयामि, तावत् प्रतीक्षितं किं भवति इति पश्यतु. दशनिमेषानन्तरमपि एवमेव अस्ति चेत् काचन समस्या अस्ति इति ज्ञायते, तदा भवत्या अपि च भवती क्रोम् नूतन क्रोम् डौन्लोड् कृत्वा स्थापयतु, तत्र इतोपि समीचीनं स्यात्. अत्र पूर्वमेव काचन समस्या जाता इति स्मरामि, तदपि कारणं स्यात्. भवती जानाति खलु क्रोम् कथं डौन्लोड् करणीयं, नूतनं क्रोम् कथं डौन्लोड् करणीयम् इति जानाति वा? अस्तु, तद् डौन्लोड् कृत्वा नूतन क्रोम् स्थापयतु, एवं लभ्यते, भवती डौन्लोड् कृत्वा स्थापयतु. तदनन्तरं ओ यत् इदानीम् अभवत्, एतत् स्टाप् अभवत्, तर्हि गिट्हब् इत्यत्र गत्वा पश्यामः क्षणम्. एतत् न सम्यक् अस्ति, अत्र कण्टेण्ट् इति करणीयम्, एतत् मास्तु. अत्र पश्यतु कमिट्स् इत्यत्र नुदति चेत् भवत्या प्रेषितम् आगतं वा इति, नागतं वा इति ज्ञायते. 2 मिनिट्स् अगो सेव् कृतम् इति दर्शयति, तर्हि भवत्याः सेव् सफलं जातम् इति ज्ञायते. अपि च अत्र गच्छति चेत् परिवर्तनानि भवती द्रष्टुं शक्नोति, किं परिवर्तितं किं नेति. तत्क्षणं प्रतीक्षा. ओहोहो, एतद् बहु दीर्घमस्ति इति न दर्शयति, तावत् परिवर्तनं कृतं वा? तावत्यः बह्व्यः पङ्क्तयः योजिताः, कीदृश्यः ताः पङ्क्तयः? रिक्ताः पङ्क्तयः एव. ओ, तावत्यः योजिताः, अस्तु, नाम तदर्थं न दृश्यते स्म प्रायेण. तदर्थमपि एतद् रक्षणे तावान् विलम्बो जातः, परन्तु अधुना सम्यक् अस्ति इति प्रतिभाति. एतत् एवं किमर्थं दर्शयति इति न ज्ञायते. एतद् आरो तत् सर्वदा दर्शयति वा? एतद् आरो अस्ति खलु, न लक्षितं पूर्वं, पूर्वं न दर्शितम्. अस्तु, किमर्थं तथा? पूर्वं मया न लक्षितं तत्र. ओ, भवत्या न लक्षितं, मयापि न दृष्टम्. अस्तु, तर्हि सद्यः अनुवर्तताम्. अपि च भवती क्रोम् अपि स्थापयतु, कदाचित् मम अस्मिन् संशयः, अत्र काचन समस्या स्यात् फैर्फाक्स् मध्ये इति, अतः क्रोम् अपि नूतनं स्थापयतु, अत्रैव कार्यं सद्यः अनुवर्तयितुं शक्नोति. अस्तु वा? अत्र विभागपङ्क्तयः कथं योज्यमानाः इति सकृद् पश्यामि. अत्र प्रस्तावना अस्ति खलु, पूर्वं प्रस्तावना. तर्हि अत्र हेश् त्रयं स्यात्, किं भवति, विभागः भवति, विभागे उपविभागः भवति,
अतः अस्मिन् विभागे एतद् अन्तर्भवति, अतः अत्र हेश् त्रयम् इति स्थापयामः उपविभागत्वं सूचयितुम्। एवमेव अग्रेपि यत्र विभागपङ्क्तिः भवति स्थापयति, मुख्यविभागः हेश् द्वयेन सूच्यते, उपविभागाः हेश् त्रयेण, तादृशं हेश् त्रयम् अस्ति अत्र, समीचीनम्। ओ क्षणं क्षणम्, उपरि उपरि उपरि, एतद् टीका इति पङ्क्तिः भवत्या स्थापिता वा? मूलं टीका न मूलं कि पूर्वमेव स्थापितं पूर्वमेव स्थापितम् आसीत्, अस्तु, तर्हि तादृशं भवती अनुवर्तितुं शक्नोति। मूल टीकायोजने कथं करणीयमिति पश्चात् वदिष्यामि अहं। मूलम् एवम् अस्ति, पश्यतु अत्र विभागपङ्क्तिः एवम् अधिकारसिद्धिः इति विभागः प्रारब्धः, स्पष्टं खलु? प्रथमपरिच्छेदे अधिकारसिद्धिः इति वर्तते इति प्रतिभाति कश्चन भागः। तादृश्यः पङ्क्तयः सद्यः योजनीयाः, अस्तु वा? अस्तु, नमस्करोमि, पिदधामि। अन्ये सन्ति वा प्रश्नाः? न अस्तु।